जय श्री राम। श्री सीतारामाभ्यां नमः। श्रीमद्वाल्मीकि रामायणं बालकाण्ड षष्ठः सर्गः। तस्यां पुर्याम् अयोध्यायां वेदवित् सर्वसंग्रहः दीर्घदर्शी महातेजाः पौरजानपदप्रियः इक्ष्वाकूणामतिरथो यज्वा धर्मव्रतो वशी महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः बलवान् निहतो मित्रवान् विजितेन्द्रियः धनैः ससंग्रहैश्चानैः चक्रवैश्रवणोपमः यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा वसन् जगदपालयत् तेन सत्याभिसन्धेन त्रिवर्गामनुतिष्ठत पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः नरास्तुष्टा धनैस्वैः अलुब्धः सत्यवादिनः नाल्पसन्निचयस्कश्चित् आसीत् तस्मिन् पुरोत्तमे कुटुम्बीयो ह्यसिद्धार्थो गवाश्वधनधान्यवान् कामी वानकदर्यो वा नृशंसः पुरुषः क्वचित् द्रष्टुं शक्यमयोध्यायान् नाविद्वान् न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलासु संयताः उदिताशीलवृत्ताभ्यां महर्षय इवामलाः नाकुण्डली नामकुटी नास्रग्वी नाल्पभोगवान् नामृष्टो नानुलिप्ताङ्गो नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कदृक् नाहस्तभरणो वापि दृश्यते नाप्यनात्मवान् नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः कश्चिदासीदयोध्यायान् न च निर्वृत्तशङ्करः स्वकर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयताश्च परिग्रहे न नास्तिको नानृतको न कश्चिद् बहुश्रुतः न सूयको न चासक्तो न विद्वान् विद्यते तथा न षडङ्गविदत्रासीन् न व्रतो न सहस्रदः न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन कश्चिन्नरो वा नारी वा न श्रीमान्नाप्यरूपवान् द्रष्टुं शक्यमयोध्यायां नापि राजन्यभक्तिमान् वर्णेष्वग्र्य चतुर्देशु देवतातिथिपूजकाः कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः दीर्घायुषो नराः सर्वे धर्मं सत्यं च संश्रिताः सहिताः पुत्रपौत्रैश्च नित्यं श्रीभिः पुरोत्तमे क्षत्रं ब्रह्ममुखं चासेत् वैश्याः क्षत्रमनुव्रताः शूद्रस्वधर्मनिरता स्त्रीन् वर्णानुपचारिणः सा तेनेक्ष्वाकुनाथेन पुरं सुपरिरक्षिता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता योधानामग्निकल्पानां पेशलानामर्षिणां सम्पूर्णकृतविद्यानां गुहाकेसरिणामेव काम्बोजविषये जातैः बाह्लिकैश्च हयोत्तमैः वनायुजैर्नदीजैश्च पूर्णाहरिहयोत्तमैः विन्ध्यपर्वतजैर्मन्त्रैः पूर्णाहैमवतैरपि मुदान्वितैरपि बलैः मातङ्गैः पर्वतोपमैः ऐरावतकुलीनैश्च महापद्मकुलैस्तथा अञ्जनादपि निष्पन्नैः वामनादपि च द्विपैः भद्रैर्मन्द्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा भद्रमन्द्रैर्भद्रमृगैः मृगमन्द्रैश्च सा पुरी नित्यमत्तैः सदा पूर्णा नागैरचलसन्निभैः सयोजने च द्वे भूयः सत्यनामा प्रकाशते यस्यां दशरथो राजा वसन् जगदपालयत् तां पुरी सममहातेजा राजा दशरथो महान् शशास समित्रो नक्षत्राणीव चन्द्रमाः तां सत्यनामां
नर्गलां गृहैर्विचित्रैरुपशोभितां शिवां पुरीमयोध्यां नृसहस्रसङ्कुलां शशासवैर्शक्रसमो महीपतिः। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये बालकाण्डे षष्ठः सर्गः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने।